महेश वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा वर्णानामर्थसिंहानामसारामस्य छन्दसामपि मङ्गलाच कर्तारसन्दैवानि विनायक भवानी शङ्करो सर्वाविश्वासरूपिणो अभ्रामिनो न पश्यन्ति सिद्धा स्वान्तः अस्ममीश्वरम् वन्दे बोधमयं नित्यं गुरु शङ्कररूपिणम् ॐ यमाहि स्थितो आदिपशुरपि चन्द्रः सर्वत्र वन्द्यते ध्यानमूलं गुरुरति पूजामूलं गुरुपदं मन्त्रमूलं गुरुवाक्यः मोक्षमूलं गुरुकृपा सीतारामगुणग्रामपुण्यराम्यविहारिणो वन्दे विशुद्धिज्ञानौ कपीश्वरकपीश्वरौ बोधभवस्थितिसहायकारिणीं कलेशहारिणीं सर्वश्रेष्ठविषितानतों रामवल्लभामम् यन्मायावस्वति विश्वमखिलं ब्रह्मादिदेवसुरः यत्तद्वादुषयो भान्ति सत्यं विद्यवथा हि भ्रमः यत्तत्पल्लमेकमेव हि भवमोदेस्तिपुरुषावन्तः वन्देऽहं तं श्रेष्ठार्णत्रं ब्रह्माख्यमिसं हरिम्